सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। देवालयेषु द्वारतोरणस्य मध्यभागे इत्युक्ते देवविग्रहं परितः मकरतोरणं भवति। तन्मध्ये राक्षसमुखं किञ्चन दृश्यते। तद्मुखं किमर्थं तत्र स्थाप्यते इति विषयम् अधिकृत्य स्कन्दमहापुराणे काचित् कथा वर्तते। पुरा कीर्तिमुखः नाम राक्षसः आसीत्। सः घोरं तपः आचरितवान्। तपसा सन्तुष्टः ब्रह्मा तस्य पुरतः प्रत्यक्षीभूय वरं प्रार्थय इति अवदत्। राक्षसोऽपि अनेकान् वरान् प्राप्तवान्। वरबलेन मदान्धः जातः सः राक्षसः समस्तं भुवनम् आक्रान्तवान्। ततः तस्य अहङ्कारः गर्वः च प्रवृद्धः। ब्रह्मा विष्णु महेश्वराणाम् अपेक्षया अहमेव श्रेष्ठः शक्तिमान् च इति सः चिन्तयति स्म। अहङ्कारेण सः सर्वान् वेदान् पीडयति स्म। तस्मात् कुपितः शिवः तं मारयितुम् अग्निदेवं प्रेषितवान्। अग्निदेवः तस्य पृष्ठतः धावितवान्। तदा कीर्तिमुखः भयेन पलायनम् अकरोत्। समग्रे भूमण्डले सः धावनं कृतवान्। अन्ततो गत्वा प्राणरक्षणार्थं सः शिवम् आश्रितवान्। तदा शिवः तं ललाटे तृतीयनेत्ररूपेण धृतवान्। ललाटे विद्यमानः कीर्तिमुखः प्रभो मम महती बुभुक्षा, खादितुं किमपि देहि इति शिवं प्रार्थयत। शिवः अवदत् भवान् स्वदेहमेव खादतु इति। राक्षसः कीर्तिमुखः मकररूपं धृत्वा पुच्छभागतः स्वदेहस्य खादनम् आरब्धवान्। खादन् खादन् सः कण्ठपर्यन्तं खादनम् अकरोत्। किन्तु शिरः कथं खादनीयम् इति तेन न ज्ञातम्। तदीया बुभुक्षा तु न समाप्ता आसीत्। सः पुनः शिवं पृष्टवान्। तदा शिवः अद्य आरभ्य सर्वेषु देवालयेषु भवान् मकरतोरणस्य मध्यभागे तिष्ठतु। देवदर्शनार्थम् आगतानां भक्तानां दुष्टविचारान् अहङ्कारान् दुराशाः च खादतु। भवान् सर्वेषां पूजापात्रं भविष्यति इति वरं दत्तवान्। ततः आरभ्य कीर्तिमुखः मकरतोरणस्य मध्यभागे राक्षसमुखाकारेण तिष्ठति। देवालयम् आगताः भक्ताः मकरतोरणस्य मध्यभागे स्थितवन्तं कीर्तिमुखम् अपि नमस्कुर्वन्ति। सः अस्माकं पापानि स्वीकरोति इति।